జై శ్రీమాత ప్రతి ఒక్క విద్యార్థి నేర్చుకోవలసిన కొన్ని శ్లోకములు గణేష శ్లోకం శుక్లాంబరధరం విష్ణం శశివర్ణం చతుర్భుజం ప్రసన్నవధనం జాయేత్ సర్వవిఘ్నోపశాంతయే గురు బ్రహ్మా గురు విష్ణు स्मै श्री गुरवे नमः सरस्वतीश्लोकं सरस्वती, सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि मे सदा ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदय श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मक्षीय संन्यासुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरसाधूला कर्तव्यं दैवमाह्निकम् विना वेङ्कटेशं ननाधो ननाद सदा वेङ्कटेशं स्मरामि स्मरामि हरेवेङ्कटेशं प्रसीद प्रसीद प्रियं वेङ्कटेशं प्रयच्छ प्रयच्छ

तुलसीं त्वां नमाम्यहम् मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योन्मामृतङ्गमया ॐ शान्ति शान्ति शान्तिः ॐ गङ्गातरङ्गकमनीय जटाकलापं गौरीनिरन्तरम् विभूशित वामभागं। नारायन प्रिय मनंग मदापहारं। वारानसी पुरपतिं भजविष्वनादं। दीपं जोतिही परब्रम्मदीप सर्वतमोपह। दीपेना साध्यते सर्वं संध्यादीप नमाद।